पूजाः तृतीयदिवसे वटुग्रहणे विनियोगः। गन्धपुष्पादि सम्पूज्य श्रीं ह्रीं क्लीं वटुकाय नमः। अथ श्रीकुसुमं श्यामं पद्माकं पीतवाससं कदम्बमालिनं कृष्णं ध्यायतं नास्ति दुर्गतिः। पवित्रैस्तवैष्णव्यो सवितुर्वः प्रसवः छिद्रेण रश्मिभिः। बटुरूप स्मृतो ब्रह्मा, बटुरूपो जनार्दन, बटुरूपो नीलकण्ठ, सर्वो हि बटुरूपक। अक्षमालाधरो ब्रह्मा, चक्रधारी जनार्दन, त्रिशूलधारी भूतेश, बटुरूप न संशय। त्वमेव ब्रह्मा, त्वं विष्णु, त्वमेव परमेश्वर, त्वमेव परमात्मा च बटु सर्वात्मने नमः। नमस्कुर्यात्। नमस्कार कर। चन्दनस्य महापुण्यं पवित्रं पापनाशनम् आपदा हरते नित्यं लक्ष्मीर्वसति सर्वदा। सिन्दूरीव प्रध्वनेषु घनासवातप्रमेह पतयन्ति योः। घृतस्य धारारसनवाजे काष्ठाभिन्नन्नोर्मिहिपिन्नवानः। अक्षनदन्तः प्रियादशोतसो भानुः प्राणविष्टयामति योजानिन्द्रते हरिः। ହଁ ରାଜା। ହଁ। କିଏ ରେକର୍ଡିଂ କରୁଛି? ସେ ଝିଅ କହିଲା। ସାମ୍ନାରେ ଦେଖ, ଦେଖିଲ କ'ଣ?